ദശകം 28 ലക്ഷ്മി സ്വയംവരവും അമൃതോൽപത്തിയും. ഗരലം തരലാനലം പുരസ്താത് ജലധേരുദ്വിജകാലകാലകൂടം അമരസ്തുതിവാദമോദനിഘ്നോ ഗിരിശസ്തന്നിപപൗ ഭവത്പ്രിയാർത്ഥം വിമധസ്തു സുരാസുരേഷു ജാതാ സുരഭിസ്താം ഋഷിഷു ന്യഥാസ്ത്രിധാമൻ ഹയരത്നമഭൂദധേഭരത്നം द्युदरुश्चाप्सरसः तानीं जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य यां विलोलः सकलो विस्पृह यां बभूव लोकः त्वयि दत्तकृते तदैव देव्यै धृतदेशेन्द्रो मणिपीठिकां व्यतारीत् सकलोपकृताभिषेचनीयैः ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्जन् अभिषेकजलानुपादितमुग्ध त्वदपाङ्गैरबभूषिताङ्गवल्लीं मणिकुण्टलपीतचेलकार प्रमुखैस्ताम् अमरादयोन्वभूषन् वरणस्रजमातमृङ्गनादां ददति सा कुजकुम्भमन्दयाना पदशिञ्जितमञ्जुनूपुरा त्वां कलिदव्रीलविलासमाससाद गिरिशद्रुकिणादि सर्वदेवान् जोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्यै निहिता त्वयनयापि दिव्यमालाम् उरसा तरसा ममानिथैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसत्तदीशण श्रीपरिवृष्ट्यां परिपुष्टमास विश्वम् अधिमोहन विभ्रमा तदानीं मदयन्ति खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनाम् अधिसम्माननया महासुरेभ्यः तरुणाबुधसुन्दरस्तदा त्वं ननु धन्वन्तरुद्धितोऽम्बुरेशेः अमृतं कलशे वहन् आर्तिं हर मारुदालयेश सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।